अभिवादये अहमस्मि सत्यप्रिया अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन् अथ वार्ताः प्रायशः सप्ताहद्वयानन्तरं अद्य उत्तरप्रदेश प्रशासनस्य आद्यं मन्त्रिमण्डलीयम् उपवेशनं विधीयते अस्मिन् उपवेशने राज्य प्रशासनं कृषकाणां ऋणमुक्तेः घोषणामपि कर्तुं शक्नोति मुख्यमंत्री आदित्यनाथ योगी वर्यः प्रथम मन्त्रिमण्डलीय उपवेशनम् अध्यक्षयिष्यति सूच्यते यत् राज्ये आहत्य सार्धैककोटिमिताः कृषकाः एतादृशाः वर्तन्ते येषां ऋणमुक्तिः करिष्यते एतदर्थञ्च प्राशासनिकस्तरे सज्जतापि सम्पूरिता अस्ति ध्यानास्पदं वर्तते यत् भाजपादलेन निजसंकल्पपत्रे कृषकाणां ऋणमुक्तेः बुन्देलखण्डस्य च विकासः प्रामुख्येन उल्लेखितम् आसीत् यस्य क्रियान्वयनं योगीशासनेन समारब्धम् निर्वाचन आयोगेन ईवीएम यंत्र विषये आपदलेन आरोपिताः आरोपाः पूर्णतः प्रत्याख्याताः आयोगेन प्रोच्यते यत् उत्तर प्रदेशे प्रयुक्त यंत्राणि मध्यप्रदेशे नैव प्रेषितानि आयोगेन दिल्ल्याः मुख्यमंत्रिणः आरोपाः आधारहीनाः प्रतिपादिताः ध्यानास्पदं वर्तते यत् आपदलनेत्रा केजरीवालेन ईवीएम यंत्रेषु वञ्चनायाः आरोपाः आरोपिताः आसन् प्रवर्तन निदेशालयेन हिमाचल प्रदेशस्य मुख्यमंत्रिणः वीरभद्र सिंहस्य दिल्ल्यां प्रायः 39 कोटि रूप्यक मूल्यस्य फार्म हाउस इति व्यावसायिक कृष्य भूमिः जडीकृता एतत् अवैध धनादान प्रसंगे जडीकृतमस्ति अत्रांतरे सीबीआई अभिकरणेन आयाधिक संपत्ति प्रकरणे वीरभद्र सिंहं विरुद्ध्य आरोपपत्रं पञ्जीकारितमस्ति उज्ज्वला योजनायाः लाभ स्वीकर्तॄणां संख्या सम्प्रति द्विकोटिपर्यन्तं सम्प्राप्ता अस्याः योजनायाः साफल्यस्य सम्बन्धः अस्याः लोकप्रियतया सह संयोज्य सन्दृश्यन्ते यत् कथं पारिवारिकमहिलाः सामाजिक सशक्तिकरणस्य परिवर्तनस्य च कथां लेखितुम् अर्हन्ति प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिनापि योजनेयं भृशं श्लाघिता आतंकवादिनः निजः कुत्सितकार्याणां दुरापादनाय प्रत्यहं विश्वस्मिन्नपि विश्वे विस्फोटनिभं कुकृत्य दुरापादयन्ति रूसदेशस्य सेंट पीटर्सबर्ग नगरे एकस्मिन् मेट्रोस्थासने सोमवासरे बम विस्फोटः दुरापन्नः विस्फोटेस्मिन् न्यूनातिन्यूनाः 11 जनाः मृत्युमुपगताः 40 अधिकाश्च व्रणिताः सूच्यन्ते हताहतेषु बालकाः अपि समाविशन्ति सम्प्रति द्रुतवार्ताः एयरसेल मैक्सिस प्रकरणे पूर्व वित्त मंत्रिणः पी चिदम्बरमस्य कथित भूमिकायाः सीबीआई अभिकरणम् अन्वीक्षणं कुरुते केन्द्रीय अन्वीक्षण विभागेन सर्वोच्च न्यायालयः एतद् विषये विज्ञापितः दिल्ल्यां नगर निगम निर्वाचनेभ्यः प्राक् कांग्रेस दले वाचा वाची संवर्धते वरिष्ठ नेत्रा ए केवालिया इत्यनेन दलत्यागस्य वक्तव्यमपि प्रदत्तम् अत्रान्तरे विधानसभायाः पूर्व उपाध्यक्ष कांग्रेसस्य वरिष्ठो नेता अमरीश गौतमः भाजपा दले समाविष्टः श्रीनगरस्य पन्थाचौक स्थले आयुधधारकैः केन्द्रीय रक्षितारक्षिबलस्य दले आक्रमणं कृतम् आक्रमणेऽस्मिन् 6 जनाः व्रणिताः ये हि चिकित्सालयेषु उपचार्यन्ते पाकिस्तान पक्षतः पुनः संघर्ष विरामोल्लंघनं विधीयते जम्मू कश्मीरस्य पूंछ क्षेत्रे पाकिस्तानेन दिगवारक क्षेत्रे गोलिका वर्षणं कृतम् भारतीय सैन्यबलेनापि मुखभञ्जनकरं प्रत्युत्तरं प्रदत्तम् निज प्राक्तन ग्राहकेभ्य लाभं प्रयच्छता एसबीआई बैंकेन आधारिक दरे अपचितिः कृतास्ति बैंकेन आधारिक दरे 15 संख्यामिता अपचितिः कृतास्ति नूतन दरः अप्रैल मासस्य प्रथम दिनांकात् क्रियान्वितो वर्तते अजमेर बम विस्फोट प्रकरणे सोमवासरे राष्ट्रीय स्वयंसेवक संघस्य नेतुः इंद्रेश कुमारस्य साध्व्याः प्रज्ञा सिंह वर्यायाश्च कृते राष्ट्रीय अन्वीक्षण दलेन अवसान विवरणं प्रस्तुतम् विषयेऽस्मिन् निर्णयः अप्रैल मासस्य 17 दिनांके भविष्यति ईरान देशे 15 तमिल धीवराः बन्धनात् विमोचिताः ये हि निगडीकृताः आसन् विदेश मंत्री सुषमा स्वराज ईरान स्थितं भारतीय दूतावासम् एतदर्थं भृशं प्राशंसत्
दक्षिण एशियाया उपक्षेत्रीय आर्थिक सहयोगस्य सप्तसदस्य देशै SASEC विजन इति प्रपत्रं प्रख्यापितम्। एतद्धि 25-25-2000 वर्षं यावत् क्षेत्रस्य विकासाय सामरिक मानचित्रस्य कार्यं करिष्यति। मानव संसाधन विकास मंत्री प्रकाश जावड़ेकर राष्ट्रीय संस्थानानां मानांकनं प्रख्यापितवान्। अस्मिन् मानांकने इंडियन इंस्टीट्यूट ऑफ साइंस इति बेंगलुरुस्थं भारतीय विज्ञान संस्थानं प्रथम स्थान भाजनीभूतम्। स्विट्जरलैंडस्य रोजर फेडररेण मियामी ओपन स्पर्धा मालायाः निर्णायक द्वन्द्वो विजितः। फेडररेण निर्णायक स्पर्धायां स्पेनस्य राफेल नाडेलः 6-3-6-4 इति अंकांतरालै पराजितः। वार्ता संस्करणमेतत् सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।